अथ प्रथमोऽध्यायः। हरिः ॐ गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधीनां त्वा निधिपतिं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधामा। गायत्री त्रिष्टुभजगत्यनुष्टुप्पङ्क्त्या सह बृहत्यश्रेहाककुप्सूचीभिः द्विपदायाश्च तुकपदास्त्रिपदायाश्च खट्पदाः छन्दायाश्च सछन्दाः सूचीभिः शाम्यन्तु त्वा। सहस्तोमाः सह छन्दस आवृतः सह प्रमारेखयः सप्तदैव्याः। पूर्वेषां पन्थामनुदृश्य धीरा अन्वाले वीरे रथ्यो नाशमेन्न। ॐ जज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति। दूरं गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीषिणो यज्ञे कृतवन्ति विदथे क्षुधीराः। यदपूर्वान् रक्षवन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु। समान्नरते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। जेनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं मा। येन जग्नस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् च सामयजुगुखे यस्मिन् प्रतिष्ठिता रथनाभाविवाराः। यस्मिंश्चित्तो सर्वभूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथिरस्वानिवयन्मनुष्यान्ने नीयते भीषुभिर्वाजिन इव। प्रतिष्ठां जदजिरां जविष्ठां तन्मे मनः शिवसङ्कल्पमस्तु। ॐ तत्सत्।